नमस्कारः। दशमश्रेण्याः मणिकासंस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं सप्तमपाठस्य घ-भागं पठामः। प्रारम्भे संख्यायाः नियमान् पश्यामः। मित्राणि, अस्मिन् भागे वयं संख्यायाः एकं नूतनं विषयं जानीमः। अधुना अहं काश्चन संख्याः लिखामि। ध्यानपूर्वकं पश्यन्तु। पुल्लिङ्गे प्रथमः, द्वितीयः, तृतीयः, चतुर्थः, पञ्चमः इत्यादयः। स्त्रीलिङ्गे प्रथमा, द्वितीया, तृतीया, चतुर्थी, पञ्चमी इत्यादयः। नपुंसकलिङ्गे प्रथमं, द्वितीयं, तृतीयं, चतुर्थं, पञ्चमम् इत्यादयः च भवन्ति। किं भवन्तः एतादृशीः संख्याः कुत्रचित् दृष्टवन्तः अथवा पठितवन्तः वा? एतादृश्यः संख्याः तु अस्माकं मणिका इति पाठ्यपुस्तके बहुषु स्थानेषु सन्ति। ताः संख्याः पाठ्यपुस्तके कुत्र कुत्र सन्ति इति अनन्तरं पश्यामः। अधुना एतासां संख्यानां प्रयोगः कस्मिन् अर्थे भवति इति किञ्चित् पश्यामः। पश्यन्तु, अत्र केचन सुधाखण्डाः सन्ति। एते सुधाखण्डाः विभिन्नवर्णयुक्ताः सन्ति। एते सुधाखण्डाः एकस्यां पङ्क्तौ क्रमशः स्थापिताः सन्ति। अधुना अहं यत् वदामि तत् ध्यानेन शृण्वन्तु। सुधाखण्डानां पङ्क्तिमध्ये प्रथमः सुधाखण्डः पीतः अस्ति। द्वितीयः सुधाखण्डः रक्तः अस्ति। तृतीयः सुधाखण्डः श्वेतः अस्ति। चतुर्थः सुधाखण्डः नीलः अस्ति। पञ्चमः सुधाखण्डः हरितः अस्ति। एतेषु वाक्येषु भवन्तः भिन्नवर्णयुक्तानि संख्यापदानि पश्यन्ति किल? एतानि वाक्यानि पठित्वा रेखाङ्कितानां संख्यापदानां कः अर्थः भवतां मनसि आयाति? प्रथमः अर्थात् पहला, आङ्ग्लभाषायां फस्ट् इति। एवमेव द्वितीयः अर्थात् दूसरा, आङ्ग्लभाषायां सेकण्ड् इति। तृतीयः अर्थात् तीसरा, आङ्ग्लभाषायां थर्ड् इति। चतुर्थः अर्थात् चौथा, आङ्ग्लभाषायां फोर्त् इति। पञ्चमः सुधाखण्डः पाञ्चवा, आङ्ग्लभाषायां फिफ्त् इति। एवं प्रकारेण वयं ज्ञातवन्तः यत् कथम् एतासां संख्यानां प्रयोगः भवति इति। प्रथमः, द्वितीयः इत्यादयः संख्याः अपि विशेषणानि भवन्ति। एताः संख्याः पूरणार्थाः संख्याः इति उच्यन्ते। एताः संख्याः कस्याञ्चित् पङ्क्तौ अथवा कस्मिंश्चित् क्रमे स्वस्य विशेष्यस्य स्थानं पूरयन्ति। अतः एव एताः पूरणार्थाः संख्याः भवन्ति। इदानीं सर्वासां पूरणार्थानां संख्यानां त्रिषु लिङ्गेषु कथं रूपाणि भवन्ति इति पश्यामः। एकतः पञ्च इति संख्यां यावत् पूरणार्थं संख्यां भवन्तः पूर्वं दृष्टवन्तः एव। ततः अग्रे इदानीं पश्यामः। आदौ पुल्लिङ्गे षट् इति संख्यायाः पुल्लिङ्गे पूरणार्था संख्या भवति षष्ठः इति। सप्त इति संख्यातः आरभ्य 10 इति संख्यां यावत् यदि मः इति योजयामः तर्हि पुल्लिङ्गे पूरणार्थाः संख्याः भवन्ति यथा सप्तमः, अष्टमः, नवमः,
दशमः इति। दशतः अग्रे 19 इति संख्यां यावत् महा इति न योजनीयः, अपितु मात्रं विसर्गः एव योजनीयः। विसर्गयोजनेन एव एताः संख्याः पूरणार्थाः भवन्ति, यथा 11, 12, 13 इत्यादि। 19तः अग्रे कः नियमः इति पश्यामः। 19तः अग्रे 20 इत्यादयः यावत्यः संख्याः सन्ति तत्र सर्वत्र तमः इति योजयामः। अत्र तमः इति योजनेन पूरणार्थाः संख्याः भवन्ति, यथा 20तमः, 21तमः, 30तमः, 40तमः, 50तमः, 60तमः, 70तमः, 80तमः, 90तमः, 100तमः, 1000तमः इत्यादि। अधुना स्त्रीलिङ्गे पश्यामः। पुल्लिङ्गे यत्र यत्र वयं महा इति योजितवन्तः, स्त्रीलिङ्गे तत्र मी इति योजयामः, यथा 7मी, 8मी, 9मी, 10मी, 20तमी, 30तमी, 100तमी, 1000तमी इत्यादयः। पुल्लिङ्गे यत्र यत्र वयं संख्यायाः अग्रे विसर्गं योजितवन्तः, स्त्रीलिङ्गे विसर्गस्य स्थाने ईकारः स्थापनीयः, यथा 11, 12, 13, 14 इत्यादयः पूरणार्थाः संख्याः स्त्रीलिङ्गे भवन्ति। एवमेव पुल्लिङ्गे यत्र तमः इति योजितं तत्र सर्वत्र तमी इति योजनीयम्, यथा 20तमी, 30तमी, 50तमी, 60तमी इत्यादयः। एवमेव सर्वासु संख्यासु भवति। अधुना किञ्चित् नपुंसकलिङ्गस्य व्यवस्थाम् अपि पश्यामः। अत्र तु अतिसरलप्रक्रिया अस्ति। पुल्लिङ्गस्य पूरणार्थासु संख्यासु सर्वत्र विसर्गस्य स्थाने यदि म इति स्थापयामः तर्हि नपुंसकलिङ्गे परिवर्तनं भवति, यथा प्रथमं, द्वितीयं, षष्ठम्, अष्टमम्, 11, 20तमं, 50तमं, 100तमं, 1000तमम् इत्यादयः। एवमेव सर्वासु संख्यासु भवति। अस्माभिः अवधातव्यः अंशः, पूरणार्थासु संख्यासु वचनस्य विभक्तेः च मर्यादा न भवति, अर्थात् अत्र 3 वचनेषु सर्वासु विभक्तिषु च रूपाणि भवन्ति, यथा प्रथमः, प्रथमौ, प्रथमाः, प्रथमं, प्रथमौ, प्रथमान् इत्यादयः। एवमेव स्त्रीलिङ्गे नपुंसकलिङ्गे अपि ज्ञातव्यम्। भवतु अधुना अधोलिखितं वाक्यं ध्यानेन पठन्तु। अद्य कलियुगं तु 52तमं शतकं प्रविशति इति। एतत् वाक्यं कालोऽहम् इति पाठे अस्ति। अधोलिखितेषु किं समीचीनम् अस्ति इति वदन्तु। वाक्ये पूरणार्था संख्या अस्ति। शतकम् इति, अद्य इति, 52तमम् इति, कलियुगम् इति। अत्र तृतीयम् उत्तरं समीचीनम् अस्ति। 52तमम् अर्थात् 52 वा। अत्र तमम् इत्यपि अन्ते श्रूयते, अतः इयमेव पूरणार्था संख्या अस्ति। इदानीम् एतस्य एव पाठस्य अग्रिमं वाक्यं पश्यन्तु। द्वितीयपरार्धे श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे 28तमे कलियुगे प्रथमचरणे। उत्तराणि वदन्तु। आम्,
अथवा न। 28तमे कलियुगे अर्थात् एषः 28तमः कलियुगः अस्ति। आम्, 28तमे इति शब्दात् पूर्वं 29तमे इति संख्या आगच्छति? न, 28तमे इति पूरणार्था संख्या अस्ति। आम्, अस्मिन् वाक्ये संख्याशब्दान् विना एव कालगणना कृता अस्ति? न। समीचीनम्। अधुना अग्रिमं वाक्यं पश्यन्तु। वयसः 32तमे वर्षे एव समाधिना प्राणान् अत्यजत्। इदं वाक्यं भवन्तः किं किम् उपादेयम् इति पाठस्य योग्यताविस्तारे पठितुं शक्नुवन्ति। अत्र वयं पश्यामः यत् 32तमे इति संख्या पूरणार्था संख्या अस्ति। अधुना नास्ति त्यागसमं सुखम् इति पाठस्य योग्यताविस्तारस्य एकं वाक्यं पश्यन्तु। यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति। तर्हि वदन्तु, अत्र पूरणार्था संख्या का अस्ति? आम्, समीचीनम्। अत्र तृतीया इति पूरणार्था संख्या अस्ति। अधुना एतस्य एव पाठस्य अग्रिमं वाक्यं पश्यन्तु। ततः महीपालः द्वितीयं नेत्रम् अपि शनैः निष्कास्य तस्मै ददौ। अत्र पूरणार्था संख्या का अस्ति? द्वितीयम् इति। अधुना सप्तमपाठस्य संवादस्य वाक्यं पश्यन्तु। अद्य जूनमासस्य 5मी तारीका इति। अत्र 5मी इति पूरणार्था संख्या अस्ति। मित्राणि, यदि वयम् उपर्युक्तान् नियमान् मनसि संस्थाप्य संख्यायाः प्रयोगं कुर्मः तर्हि संख्यासम्बन्धिनां संशयानां निवारणं निश्चयेन भवेत्। एवम् अनेन सह संख्या इति पाठस्य चतुर्थः भागः अत्रैव समाप्तः भवति। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।